चेतशीतलयन्तु नः पशुपतेः आनन्दजीवातवो नम्राणां नयनाध्वसीमशुशरच्चन्द्रातपोपक्रमाः संसाराख्यसरोरुहाकरखलीकारे तुषारोत्कराः कामाक्षि स्मरकीर्तिबीजनिकरास्त्वन्मन्दहासाङ्कुराः कर्मौघाख्यतमः कचाकचिकरान् कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवनक्षेमङ्करानङ्कुरान् एवक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्भोरुहा द्वेषोद्घोषणचातुरीमिव तिरस्कर्तुं परिष्कुर्वते कुर्युर्नः कुलशैलराजतनये कूलं कषं मङ्गलम् कुन्दस्पर्धनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः एकामाक्षि समस्तसाक्षिनयनं सन्तोषयत्यान्तरम् कर्पूरप्रकरा इव प्रसृमराः पुंसामसाधारणाः कम्रेण स्नपयस्व कर्मकुहना चोरेण मारागमव्याख्याशिक्षणदीक्षितेन विदुषामक्षेण लक्ष्मीपुषा कामाक्षि स्मितकन्दलेन कलुष स्फोटक्रियाचुञ्चुना कारुण्यामृतवीचिका विहरण प्राचुर्यधुर्येण माम् त्वन्मन्दस्मितकन्दलस्य नियतं कामाक्षि शङ्कामहे बिम्बः कश्चन नूतनः प्रचलितो नैषाकरः श्रीकरः किञ्च क्षीरपयोनिधिः प्रतिनिधिः सर्वाहिनी वीचिका बिब्बो कोऽपि विडम्ब एव कुहना मल्लीमतल्लीरुचः दुष्कर्मार्गनिसर्गकर्कशमः सम्पर्कतप्तं मिळः पङ्कं शङ्करवल्लभे मम मनः काञ्चीपुरालङ्क्रिये अम्ब त्वन्मृदुलस्मितामृतरसे मङ्क्त्वा विधूय व्यथाः आनन्दोदयसौधशृङ्गपदवीम् आरोढुमाकाङ्क्षति नम्राणां नगराजशेखरसुते नाकालयानां पुरः कामाक्षि त्वरया विपत्प्रशमने कारुण्यधाराः किरन् आगच्छन्तमनुग्रहं प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहास एव तनुते नाथे सुधाशीतलः कामाक्षि प्रथमानविभ्रमविधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहास एव गिरिजे मुष्णातु मे किल्बिषम् यं द्रष्टुं विहिते करग्रहउमे शम्भुस्त्रपामीलितम् स्मेरं कारयति स्म ताण्डवविनोदाहिण्डिना तण्डुना क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः
मुक्तिर्द्रष्टुमशक्यमेव मनसा मूढस्य मे चक्षुषो मार्गं दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियम् ज्योत्स्नाकान्तिभिरेव निर्मलतरं नैशाकरं मण्डलम् हंसैरेव शरद्विलाससमयव्याकोचमम्भोरुहम् स्वच्छैरेव विकस्वरैरुडुगणैः कामाक्षि बिम्बं दिवः पुण्यैरेव मृदुस्मितैस्तव मुखं पुष्णाति शोभाभरम्